ॐ श्री गणेशाय नमः। श्री आञ्जनेयाय नमः। आञ्जनेय गायत्री ध्यानम्। श्री आञ्जनेय स्वामी परदेवताभ्यो नमः। ध्यानम्। उद्यदादित्यसङ्कासम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्याम् कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशं मक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयं मतिपाटलाननं कञ्जनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घसिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाय आदाय तेनेह ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोस्पदीकृतवारसिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भास्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्तण्डं गोस्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् आञ्जनेयत्रिकालवदनं प्रातः स्मरामि हनुमन्ननन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दं सर्वार्थिसिद्धिसदनं प्रथितप्रभावम् माध्यमं नमामि व्रजिनार्णवतारणेकाधरं शरण्यमुदितानुपमप्रभावम् सीताधिसिन्धुं परिशोषणकर्मदक्षं वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयम् सायं भजामि शरणोपस्मृताखिलार्थे पुञ्जप्रणाशनविधौ प्रथितप्रतापम् अक्षान्तकं सकलराक्षसवंश धूमकेतुं प्रमोदितविदेहसुतं दयालुम् श्री आञ्जनेय स्वामी परदेवताभ्यो नमः। ध्यानम् उद्यदादित्यसङ्कासम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्याम्
कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयम् अतिपाटलाननं कञ्जनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घसिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाय आदाय तेनेह ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहम् धनुजवनकृशानं ज्ञानिनामग्रगण्यम् सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि गोस्पदीकृतवारसिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भास्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्तण्डं गोस्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमोख्यं श्रीरामदूतं शिरसा नमामि ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् आञ्जनेयत्रिकालवदनं प्रातः स्मरामि हनुमन्ननन्दवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दं सर्वार्थिसिद्धिसदनं प्रथितप्रभावम् माध्यमं नमामि व्रजिनार्णवतारणेकाधरम् शरण्यमुदितानुपमप्रभावम् सीताधिसिन्धुं परिशोषणकर्मदक्षम् वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयम् सायं भजामि शरणोपस्मृताखिलार्थे पुञ्जप्रणाशनविधौ प्रथितप्रतापम् अक्षान्तकं सकलराक्षसवंश धूमकेतुं प्रमोदितविदेहसुतं दयालुम् श्रीआञ्जनेयस्वामी परदेवताभ्यो नमः ध्यानम् उद्यदादित्यसङ्कासम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयम् अतिपाटलाननं कञ्जनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घसिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाय आदाय तेनेह ददाह लङ्काम्
नमामि तं प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहम् धनुजवनकृशानं ज्ञानिनामग्रगण्यम् सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि गोस्पदीकृतवारसिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भास्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्तण्डं गोस्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् आञ्जनेयत्रिकालवदनं प्रातः स्मरामि हनुमन्ननन्दवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दं सर्वार्थिसिद्धिसदनं प्रथितप्रभावम् माध्यमं नमामि व्रजिनार्णवतारणेकाधरम् शरण्यमुदितानुपमप्रभावम् सीताधिसिन्धुं परिशोषणकर्मदक्षम् वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयम् सायं भजामि शरणोपस्मृताखिलार्थे पुञ्जप्रणाशनविधौ प्रथितप्रतापम् अक्षान्तकं सकलराक्षसवंश धूमकेतुं प्रमोदितविदेहसुतं दयालुम् श्री आञ्जनेयस्वामी परदेवताभ्यो नमः। ध्यानम् उद्यदादित्यसङ्कासम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनम् कपीशम् अक्षहन्तारम् वन्दे लङ्काभयङ्करम् आञ्जनेयम् अतिपाटलाननम् कञ्जनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम् उल्लङ्घसिन्धोः सलिलं सलीलम् यशोकवह्निं जनकात्मजाय आदाय तेनेह ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यम् सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि गोस्पदीकृतवारसिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं
तत्र तत्र कृतमस्तकाञ्जलिम् भास्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्तण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवदनं प्रातः स्मरामि हनुमन्ननन्तवीर्यं श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दं सर्वार्थिसिद्धिसदनं प्रथितप्रभावम् माध्यमं नमामि व्रजिनार्णवतारणेकाधरं शरण्यमुदितानुपमप्रभावं सीताधिसिन्धुं परिशोषणकर्मदक्षं वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयं सायं भजामि शरणोपस्मृताखिलार्थे पुञ्जप्रणाशनविधौ प्रथितप्रतापम् अक्षान्तकं सकलराक्षसवंश धूमकेतुं प्रमोदितविदेहसुतं दयालुम् श्री आञ्जनेय स्वामी परदेवताभ्यो नमः। ध्यानम् उद्यदादित्यसङ्कासम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनम् कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आञ्जनेयं मतिपाटलाननं कञ्जनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् उल्लङ्घसिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाय आदाय तेनेह ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अतुलितबलधामं स्वर्णशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। गोस्पदीकृतवारसिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भास्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् अमिषीकृतमार्तण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे
वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवदनं प्रातः स्मरामि हनुमन्ननन्तवीर्यम्। श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दम् सर्वार्थिसिद्धिसदनं प्रथितप्रभावम्। माध्यमं नमामि व्रजिनार्णवतारणैकाधरम् शरण्यमुदितानुपमप्रभावम्। सीताधिसिन्धुं परिशोषणकर्मदक्षम् वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयम्। सायं भजामि शरणोपस्मृताखिलार्ते पुञ्जप्रणाशनविधौ प्रथितप्रतापम्। अक्षान्तकं सकलराक्षसवंश धूमकेतुं प्रमोदितविदेहसुतं दयालुम्। श्री आञ्जनेय स्वामी परदेवताभ्यो नमः। ध्यानम् उद्यदादित्यसङ्कासम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम्। श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम्। अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनम्। कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। आञ्जनेयम् अतिपाटलाननं कञ्जनाद्रिकमनीयविग्रहम्। पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। उल्लङ्घसिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजाय। आदाय तेनेह ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम्। अतुलितबलधामं स्वर्णशैलाभदेहम् धनुजवनकृशानं ज्ञानिनामग्रगण्यम्। सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि। गोस्पदीकृतवारसिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे अनिलात्मजम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिम्। भास्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। अमिषीकृतमार्तण्डं गोस्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। आञ्जनेयत्रिकालवदनं प्रातः स्मरामि हनुमन्ननन्तवीर्यम्। श्रीरामचन्द्रचरणाम्बुजचञ्चरीकं लङ्कापुरीदहननन्दितदेववृन्दम् सर्वार्थिसिद्धिसदनं प्रथितप्रभावम्। माध्यमं नमामि व्रजिनार्णवतारणैकाधरम् शरण्यमुदितानुपमप्रभावम्। सीताधिसिन्धुं परिशोषणकर्मदक्षम्
वन्दारुकल्पतरुम् अव्ययम् आञ्जनेयम् सायं भजामि शरणोपस्मृताखिलार्ते पुञ्जप्रणाशनविधौ प्रथितप्रतापम् अक्षान्तकं सकलराक्षसवंश धूमकेतुं प्रमोदितविदेहसुतं दयालुम्